ओम श्री गणेशाय नमः। अथ पञ्चोदशाध्यायः। श्री भगवान् वाच उदमूलमधश्याखम् अश्वत्थं प्राहुरव्यं चन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदश्चोलं प्रसुतास्तस्य चाका गुणा प्रबुद्धा विषय प्रवाला अदश्च मूलानेन संततानि कर्मानुबन्धीनि मनुष्यलोके। प्रथमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेहं सविज्ञानमिदं वक्ष्याम्यसे सत यज्ज्ञात्वनेह भूयोऽन्यज्ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वत् भूमिरापो न लो वायु खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अर्जुन वाच एवं सततयुक्ताय भक्ता स्वां पर्युपासते ये चाप्य क्षरमव्यक्तं ते क्षमं समुत्थते। श्री भगवान वाच मय्यावेश्य मनो ये मां नित्ययुक्त उपासते श्रद्धया पर्युपेतास्ते मे युक्त तमाहमता ये त्वक्षरम निर्देश्यम् अव्यक्तं पर्युपासते ये चाप्य क्षरम अव्यक्तं तेषां के योगवित्तमा संयम्येन्द्रियं ग्रामं सर्वत्र समबोधय ते प्राप्नुवन्ति मामेव सर्वभूतहितेरता। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ताय गतिर्दुःखं देहवद् पीडवाप्यते। ॐ स्वस्ति न इन्द्रो विधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षयो अनिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातो पिखादस्वामरुतः पिषणि मातरः शुभं यावानो विधथेषु जग्मयः अग्नेजिह्वामनवः सूरा चक्षसो विश्वेनुदेव अवशागमन्निः। ॐ भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येमाक्षाभिर्यजत्राः स्थिरैरङ्गैतुस्तव गुंसस्तनुद्व्यशेमहि देवहितं यदायुः सतमिन्नो शरदोऽन्तिदेव यत्र नश्चक्राचरसन्तनूनां मा पुत्राशो यत्र पितरो भवन्ति मानो मध्यारिरिक्तारुर्गन्तोः आदितिर्द्यौरदितिरन्तरिक्षामदिति माता स पिता स पुत्रः विश्वे देवा आदिति पञ्च जना आदिति जातम् आदिति जानी।